मिति वादे ब्रह्म रूपकार्यस्य ज्ञानेच्छादीनां च प्रकृतिपादानकत्वाभावेन अद्वैतवाद इव प्रकृतिस्सर्वकार्योपेति इति वक्तुम् अशक्यत्वात् ब्रह्मरूपकार्ये ब्रह्मणस्तत्तच्छरीरावच्छेदके च कृष्णैकदेशविकल्पप्रसरा प्रतिक्षेपाच्च तथा विप्रतिषेधाच्च इति पंचरात्राधिकरणसूत्रे विप्रतिषेधात् इति पदस्य पंचरात्र प्रामाण्य समर्थनार्थत्वोपपादयिषया पंचरात्रेऽपि जीवोत्पत्ति प्रतिषेधादित्यर्थो दर्शितः। विस्मरण शब्दस्य स्मरण इव विरोधवाचिनो विप्रतिषेध शब्दस्य न प्रतिषेधे शक्तिः अस्ति इति गौणी लक्षणा वा क्लिष्टा जघन्यावृत्तिरेव तत्र गतिः। मम ध्वनिः श्रूयते सम्यक्? आमाम्। पांचरात्रगतैरेव जीवोत्पत्ति प्रतिषेधवचनैः तत्रत्य तदुत्पत्तिप्रतिपादकवचनानां विरोधात् तद्विरोध समाधानार्थं तदुत्पत्तिवचनानां गौणार्थः कल्पनीय इत्येवं विप्रतिषेधादिति पदस्य विप्रतिषेधाच्चासामञ्जस इति अत्रैव परस्परविरोधाद् अप्रामाण्यसमर्थनार्थत्वेन प्रतीयमानस्य प्रामाण्यसमर्थने तात्पर्याङ्गीकारे तुल्यस्सर्वेषाम् इति जैमिनीसूत्र इव व्यवधारणकल्पना समाश्रयणीया। तथा नुकृतेस्तस्य च इति दहराधिकरण गुणसूत्रस्य दहराकाशो जीवो न भवति जीवानुकार्यत्वात् अनुकर्तृनुकार्ययोर्भेदावश्यं संभवात् इति स्वरसतो अर्थः प्रतीयते। कथं? दहर उत्तरेभ्यः इति सूत्रम् आरभ्य दहरः परमेश्वरोऽन्यो वा इति विचारो दहरो धर्मित्वेन अनुवर्तते स एव अल्पश्रुतेरिति चेदुक्तम् इत्यव्यवहितसूत्रेऽपि अल्पपरिणामश्रुतेर्दहरो जीव इति शङ्का निराकरणार्थे धर्मी इत्यत्रापि धर्मिणस्तस्यानुवृत्तिः स्वरसतो लभ्यते। इतरपरामर्शात् स इति चेन्न न असंभवाद् इति सूत्रम् आरभ्य दहर प्रकरणे य एष संप्रसादो अस्मात् शरीरात् समुत्थाय इत्यादि वाक्ये जीव परामर्शात् दहरो जीव इति पूर्वपक्ष निराकरणस्य प्रवृत्तत्वान् न जीव इति साध्यं लभ्यते। तस्य इत्यस्य जीवो परामर्शित्वम् अपि तस्मिन् सूत्रे स इति तस्य प्रस्तुतत्वाद् एव लभ्यते। दहर उत्तरेभ्यः इति सूत्रे दहरस्य प्रस्तुतत्वेऽपि तत्रैव तदनुकृतैः असंभवेन तत्परामर्शानौचित्यात् अस्य अनुकृतेरिति हेतोस्तत्कर्मकानुकृतिर्कर्तृत्वम् अर्थयति। यद्यपि झटिति प्रतीयते तथापि एतं सेतुं तीर्त्वापि नक्तं महरेवाभिनिपद्यते सकृद्विभातु ह्येष ब्रह्मलोक इति धरवाक्यशेषे धर आकाशं प्राप्तस्य सततोदितप्रकाशकत्वे धराकाशस्य सततोदितप्रकाशतायाः हेतुत्वाभिधानात् तदर्थविषयस्यापि सौत्रहेतोस्तत्कर्तृकानुकृतिकर्मत्वरूपे तदनुकार्य कार्यत्वम् अर्थ इति लभ्यते। एवमेव अर्थसंक्षिप्य भाष्ये प्रदर्शयिष्यते। परभाष्ये तु इदं सूत्रं प्रजापतिवाक्योदितापहत आत्मत्वादिगुणको विमुक्तबन्धः प्रत्यगात्मा दहराकाशो न भवति। दहराकाशानुकर्तृत्वाद् इत्यर्थपरत्वेन व्याख्यातम्। तस्य तदनुकर्तृत्वं निरञ्जनः परमं साम्यमुपैति इत्यत्र श्रूयत इति चोदाहृतम्। तत्र दहर उत्तरेभ्यः इति सूत्रम् आरभ्य धर्मित्वेन अनुवृत्तं दहरम् इतपरामर्शात् इति सूत्रतस्साध्यत्वेनानुवृत्तं जीवत्वाभावं च परित्यज्य तथात्वेन अनुवृत्ततया अत्यन्ताप्रतीतधर्मिसाक्ष्यापेक्षणेन सूत्रयोजनायाम् अतिक्लेशः स्पष्ट एव। व्यर्थश्चायं क्लेशः अनुवृत्तधर्मिसाध्यपेक्षणे
अपेक्षणैव इष्टसिद्धि यद् अनुरक्तधर्मसाध्या अपेक्षणैनैव इष्टसिद्धिर्भवति। तो ये अनुवृत्ततया अत्यंत प्रतीति धर्म साध्य अपेक्षणेन सूत्र योजना तत्र किं सूत्र योजनायाम् अतिक्लेशः। तो ये सूत्र योजनायाम अध्याहारादिभिः सूत्र योजनायाम महत्कष्टम् अनुवृत्त्या साध्यत्वेन अनुवृत्तं जीवत्वाभावं च परित्यज्य तथात्वेन अननुवृत्ततया अत्यंत अप्रतीति धर्मिसाध्य अवेक्षणेन सूत्रयोजनायाम् अधिक्लेशः इति स्पष्ट एव व्यर्थश्चायं क्लेशः। कथं व्यर्थः? अनुवृत्तधर्मिसापेक्ष साध्य अपेक्षणैव इष्टसिद्धिः। यदि अनुवृत्त धर्मी साध्य अपेक्षणेनैव इष्टसिद्धिर्भवति तो ये धर्मी साध्यापेक्षणेन सूत्रयोजना रूप कष्टं जी स्वामी। क्लेशः वा किमर्थं स्यात्? न च तदपेक्षणे तस्यानुकृतेरित्यनेन निर्दिष्टस्य दहराकाशानुकर्तृत्वस्य हेतोः अन्वयो न स्यात् इति वाच्यम्। वाच्यम्। तस्य जीवानुकार्यत्वार्थताया दर्शितत्वात् अनुकृतेरेव अनुकर्तयेव सम्बन्धस्वारस्ये अनुकृतेः अनुकर्तरि एव सम्बन्धस्वारस्ये तस्य इत्यस्य जीवपरतया जीवस्य दहराकाशानुकर्तृत्वादि इत्यर्थपरत्व संभवात् च। संभवः कृते इति बादरायणम् अनुकृतिसूत्रं स्मर्यते? नैव। तत्र ये अनुकृतिसूत्रम् अस्य पूर्वम् अपि किमासीत्? ये निरञ्जनः परमं साम्यम् उपैति विद्वान् तु स्मृति श्रुतिवाक्यम् एतत् सूत्रं नास्ति। जी स्वामिचरणः। उपरि तथा सति हेतुः पक्षवृत्तिर्न स्यादिति चेत् सत्यं तथापि पक्षवृत्ति हेतोः इति सूत्रमस्ति उपरि उदाहृतं तत्र उदाहरणम् अस्ति स्वामिचरणः। अनुकृतेस्तस्य च इति ब्रह्मसूत्र 1:3-22। जी। तथापि पक्षवृत्ति हेतोर्जीवानुकार्यत्वस्य समान संविद संवेद्यतयो तया उपनायको भवत्येव। नहीं साक्षात् पक्षवृत्ति हेतुरेव सूत्रेषु व्यपदिश्यते। किंतु यथा कथंचित् पक्षवृत्ति हेतुः उपनायको भी प्रायेण सर्वैरपि सूत्रकारैः तदशिष्यं संज्ञा प्रमाणत्वात् लुब् योगा प्रख्यानात् आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानां लुब् योगा प्रख्यानात् ये पाणिनीय सूत्रं वर्तते। जी तदशिष्यं संज्ञा प्रमाणत्वात् ये पाणिनीय सूत्रं वर्तते। जी आम्नायस्य क्रियार्थत्वात् अनर्थक्यमतदर्थानाम् इति जैमिनीय सूत्रं वर्तते। जी समझे। धर्मस्य शब्दमूलत्वात् शब्दम् अनपेक्षं स्यात् इत्यपि जैमिनीय सूत्रं वर्तते। मंत्रायुर्वेद अशब्दम् अनपेक्षं स्यात्। अशब्दम् अनपेक्षं स्यात् सत्यं समझे। द्वितीये सूत्रे प्रथमे द्वितीय प्राधिकरणे आम्नायस्य क्रियार्थत्वात् अनर्थक्यमतदर्थानां धर्मस्य शब्दमूलत्वात् अशब्दमनपेक्षं स्यात्। जी समझा। मंत्रायुर्वेद प्रामाण्यम आप्त प्रामाण्यात् न चतुष्टुम ऐतिह्यार्थापत्ति संभवा भाव प्रामाण्यात् ज्योतिश्चरणाभिधानात् न प्रयोजनवत्वात् इत्यादि सूत्रेषु हेतुतया निर्दिष्टो दृश्यते। किंच परिकल्पित धर्मिसाध्यापेक्षेण एव हेतोः अन्वयः। नहि प्रजापति वाक्य निर्दिष्ट दहराकाश अनुकृतत्वं निरञ्जनः परमं साम्यमुपैति इति मुण्डकश्रुतिः प्रतिपादयति इति भ्रान्तोऽपि भणति।
न वा अत्र प्रजापतिविद्यायां तथा भूतं वाक्यम् अस्ति। एष सम्प्रसादोऽस्मात् शरीरात् समुत्थाय परं ज्योतिः उपसम्पद्यस्वेन रूपेण अभिनिष्पद्यत इति तत्र श्रूयत इति चेत् किं ततः तद्धि जीवस्य मुक्तिदशायाम् अपहत पापमत्वाद्यभिव्यक्तिमात्रं प्रतिपादयति, न तु तदभिव्यक्त्या धराकाशम् अनुकरोति इति प्रतिपादयति। ततः अर्थतः तत्सिद्धेत् इति चेत् सिद्धिर् यदि जीवस्यापहत पापमत्वादि प्राप्तौ धराकाशस्य अपहत पापमत्वादिकं हेतुत्वेन निर्दिशेत् न तु निर्देशो अस्ति। ननु दहरस्यापहत पापमत्वादिकम् उक्त्वा तदुपासनाफलत्वेन जीवस्य तदभिव्यक्तितया तस्य दहरानुकरणम् अर्थतः सिद्धयेत् इति चेन्न प्रजापति विद्योदितो जीव एव दहरः। तदुदित मुक्तिदशाभिव्यंग्य जीवगत पहत पापमत्वादि व्यतिरेकेण दहराकाश गत नित्याभिव्यक्त्या पहत पापमत्वादि सद्भावे नास्ति प्रमाणम्। जीवगतं सोपासनाभिव्यंग्यमेव तद्दहर वाक्येऽपि कीर्त्यते इत्याशंक्या निराकरणाय हि परमते अस्य सूत्रस्य प्रवृत्तिः। तथा शंकमानं प्रति जीवगतापहत पापमत्वाद्यनुकार्यं दहराकाशे अन्यद पहत पापमत्वादिकं सिद्धं कृत्वा जीवे एतावता पूर्वपक्षः वर्तते। जी स्वामित्रः। परमते अस्य सूत्रस्य प्रवृत्तिः तथा शंकमानं प्रति जीवगत अपहत पापमत्वादि अनुकार्यं दहराकाशे अन्यद अपहत पापमत्वादिकं सिद्धं कृत्वा जीवे दहराकाशानुकर्तृत्व हेतुः कथम उपादीयेत ननु जीवगत अपहत पापमत्वादि अभिव्यक्तिः अवश्यं मन्यानुकरण रूपा वाच्या परमं साम्यमुपैति इति श्रुत्यन्तरात्। तथा च जीवादन्यत्र क्वचित् अपहत पापमत्वादि सिद्धिः अन्वेषणीया। न च दहरवाक्यं विना श्रुत्यन्तरे तदुक्तम् अस्ति। अतो दहरवाक्यमेव अनुकार्य समर्पकं पर्यवस्येद् इति दहराकाशानुकृतित्व हेतुसिद्धिरिति चेत् तर्हि हेतुसिद्ध्यन जीवदहराकाशयोर्भेदम् आदायैव सिद्ध्यति इति तेन हेतुना किं साधनीयम्? अपि च न केवलं भेदमात्रम् अपेक्ष्य हेतुसिद्ध्यति किन्तु धराकाशस्य ब्रह्मत्वं च अपेक्ष्य परमं साम्यमुपैति इति श्रुतौ ब्रह्मानुकरणस्य श्रुतत्वात्। अतः प्रयाससाध्यस्यापि प्रागेव सिद्धिम् अपेक्ष्य प्रवृत्तोऽयं हेतुः इति सुतरां व्यर्थः स्यात् इत्यलं प्रपञ्चेन। तथा शास्त्रयोनित्वादिति सूत्रहेतौ पूर्वसूत्रेव प्रतिज्ञात्वेन योजयितुं शक्ये परभाष्ये ब्रह्मशास्त्र प्रतिपाद्यम् इति प्रतिज्ञाम् अध्याहृत्य हेतो साध्य वैशिष्ट्य परिहारार्थं अभक्षादिवत् अवधारण गर्भतया शास्त्रेतरा प्रमाणकत्वादित्यर्थे पर्यवसानम् उक्तम्। तदपि अतिक्लिष्टमिति स्पष्टमेव। एवं अन्यान्य अपि उदाहरणानि ऊहनीयम्। अप्रसिद्ध श्रुतिस्मृत्यादिकल्पनावलम्बन भाष्यकारादिभिः अस्तु कृष्णमपि शास्त्रं कलुषितम् इति स्पष्टमेव। एवं आर्वाचीन भाष्यादि प्रणेतॄणां ये पूर्वोपदेष्टार आसन् तानुद्दिश्य पूर्वाचार्यैः कलुषितम् इत्युक्तिः। ननु अत्र श्लोके विदुषां ब्रह्मदर्शन इत्यत्र विदुषाम् इति षष्ठी न युक्ता। उभयप्राप्तौ कर्मणि इति सूत्रेण कर्तृकर्मोभयप्राप्तिमतः कृतो योगे कर्तरि षष्ट्याः प्रतिषिद्धत्वात्। किन्तु अंतर्धौ एनादर्शनम् इच्छति इति सूत्रगते यत्पद इव दर्शनकर्तृपरे विद्वत्पदे तृतीयया भाव्यम्।
उच्यते यत्र कर्तृकर्मणो उभयोर्विशिष्य विवक्षा विषयतया प्राप्तिः स एव उभय प्राप्तौ इति सूत्रस्य विषयः। यथा आश्चर्यो गवान् दोहो शिक्षिते नागो शिक्षितेन पालकेन पालकेन इति गावः किलाजादिवत् सुदोहा न भवन्ति। अयं आश्चर्यो गवां दो अत्र जी समझ किं वर्तते षष्ठी विभक्तिः विदुषां ब्रह्मदर्शने अत्र विदुषां षष्ठिः विदुषाम् इति षष्ठी न युक्ता। न युक्ता। तत्र उदाहरणम् उभयप्राप्तौ कर्मणि कर्मणि इति सूत्रेण कर्तृकर्म उभयप्राप्तिः ब्रह्मदर्शनं तत्र ब्रह्मदर्शनं कर्मपि वर्तते करणमपि वर्तते कर्तापि वर्तते प्राप्तिम् अतः कृतो योगे कर्तरि षष्ट्या प्रतिषिद्धत्वात् कृतो योगे कर्तरि षष्टिः न भवति प्रतिषिद्धं किन्तु अन्तर्धौ येनादर्शनमिच्छति अन्तर्धौ येनादर्शनमिच्छति इति सूत्रेण सूत्रगते यत्पद इव दर्शनकर्तृपरि विद्वत्पदे तृतीया भाव्य भाव्यं जय स्वामिचरण। उच्यते एतावता शङ्काये षष्ठी यत्र विदुषां ब्रह्मदर्शने इत्यत्र षष्ठी समीचीनं नास्ति। नास्ति यत्र यत्र कर्तृकर्मणोरुभयोर्विशिष्य विवक्षा विषयतया प्राप्तिः स एव उभयप्राप्तौ इति सूत्रस्य विषयः। उभयप्राप्तौ कर्मणि अनेन सूत्रेण यद्भवता विदुषां ब्रह्मदर्शने इत्यस्मिन् वाक्ये षष्ठी निषिद्धा प्रतिषिद्धा तत्र उभयोः उभयप्राप्तौ इति सूत्रविषयः किं भवति यत्र कर्तृकर्मणोरुभयोः विशिष्य विवक्षा विषयतया प्राप्तिर्भवति तदत्र न भवति। कवितस्य उदाहरणम् आश्चर्यो गवां दोहो अशिक्षितेन आगोपालकेन तो तत्र गावः के राजादिवत् सुदोहा न भवन्ति। अयं च अशिक्षितो नापि गोपालः आश्चर्यो गवां दोहो अशिक्षितेन गोपालः अपि नास्ति अशिक्षितः अपि वर्तते गोदोहनादौ तो अनेन यत् गावः दुग्धा गवां दोहनं कृतं तदाश्चर्यम् आश्चर्यः अयं च अशिक्षितो नापि गोपालः तथापि अनेन एतासां दोहो अयम् आश्चर्यः इति प्रतिपिपादयिषित आश्चर्योपपादनार्थ अर्थयात् या अत्र कर्तृकर्मणो भयोपि विशिष्य विवक्षायाः विषयता प्राप्तिरस्ति तत्र उभयप्राप्तो कर्म सूत्रेण षष्ठी न निषिध्यते। जी समझ अंतर्धौ इति किंचित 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 जी अंतर्धौ ये सूत्रं वर्तते अंतर्धौ येनादर्शनमिच्छति अंतर्धौ इति सूत्रे शब्दानुपातत्वे अपि अंतरंग प्रत्यासत्या लब्धस्यात्मनः कर्मणोऽपि येन इति निर्दिष्टस्य कर्तुरिव सास्ति। जी समझ अन्य कर्मकोपाध्यायात् कर्मक उपाध्याया दर्शनेन उपाध्याया दर्शन इच्छायाम् उपाध्याय उपाध्यायस्य अपादान संज्ञा मा भूत् इत्येवम् अर्थम् अर्थम सत्यम हम इह तु व्याससूत्रम् इदम् अत्यंत परिच्छेद्यस्य ब्रह्मणोऽपि परिच्छेद्ये निरपेक्षकारणम् इत्येव सूत्रोत्कर्ष प्रतिपादनपरे वाक्ये कर्मविशेषवत् कर्तृविशेषणस्य विदुषाम् इत्युपातस्यापि न विशिष्य विवक्षा विषयतया प्राप्तिरस्ति। तस्मात् उभयप्राप्तौ कर्मणि इत्यस्य नायं विषयः। तद्विषयत्वेपि वा शेषे विभाषा इति वार्तिकेन तस्य विकल्पितत्वात् शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा इति पक्षे षष्ठ्यपि युज्यत एव। ननु तथापि ब्रह्मदर्शनम् इति समासो न युज्यते। प्रतिपद विधाना षष्ठी न समस्यत
इत्यपोद इत्यपोदितस्य षष्ठीसमासस्य कृद्योगलक्षणा षष्ठीसमस्यत इति वार्तिकान्तरेण प्रतिप्रसूतत्वेपि कर्मणि चेति सूत्रेण कर्मणि षष्ठ्याः समासप्रतिषेधात् इति चेत् अत्रेयं शाब्दिकमर्यादा कर्मणि इति शब्दम् उच्चार्य या षष्ठी विहिता तया समासनिषेधः न कर्मणि षष्ठीमात्रस्य। तस्याः तस्याः समासनिषेधः जी जी समीचीनं। कर्मणि इति कर्मणि शब्दानन्तरं कर्मणि षष्ठी कर्मणि इत्यत्र या षष्ठी उद्दिष्टा तस्याः समासनिषेधः जी न कर्मणि षष्ठी मात्रस्य। मात्रस्य तथा सति परां भेत्ते पुरां इत्यादौ भेत्ते पुरां भेत्ते इत्यादौ षष्ठी समासनिषेधः निषेधस्येत निषेधः निषेधस्येद एव सिद्धतया षष्ठी समास निषेधस्य इत एव सिद्धतया कर्तरि विहिताभ्यां त्रिजगाभ्यां युगे षष्ठी समास निषेधकस्य त्रिजगाभ्यां कर्तरि इति सूत्रस्य अनारंभणीयता पत्तेः। सत्यं तथा च अत्रोभय प्राप्तौ इति सूत्रा प्रवृत्ति अत्रोभय प्राप्त इति सूत्रं सूत्रस्य प्रवृत्ति अत्र न भवति। कर्मणि शब्दम् उच्चार्य षष्ठी विहिता किन्तु कर्तृकर्मणोः कृति इति सूत्रगतं कर्तृकर्मणोरिति शब्दम् उच्चार्य इति नात्र समासनिषेधप्रसङ्गः। अत्र चिन्त्यते उभयप्राप्तौ इति सूत्रं कर्मणि षष्ट्याः प्राप्त्यर्थं नियमार्थं वा न भवति। कर्तृकर्मणोः कृति इति पूर्वसूत्र सूत्रतः तस्या नित्यमेव प्राप्तत्वात् किन्तु कृद्योगे सर्वत्र कर्तरि षष्ठी प्राप्ता उभयप्राप्तिमति तत्प्रतिषेधार्थम् अतएव उभयप्राप्तौ कर्मणि इति प्रतिषेध अकादिप्रयोगे अप्रतिषेधः शेषे विभाषा इति सूत्रवार्तिके षष्ठीप्रतिषेधमेव तस्य सूत्रस्य अर्थं कृत्वा तस्य प्रतिषेधस्य भेदिका रुद्रस्य जगतो विभत्सा रुद्रस्य जगत इत्यादि प्रयोगे पवादः शेषे प्रतिषेधस्य विकल्पश्च दर्शितः। एवञ्च कर्मणि इति विहिता षष्ठी एव न अस्ति इति कथं तद् विषयत्वं कर्मणि चेति सूत्रस्य स्यात् इति अत्रेदं कर्मणि विहिता षष्ठी एव अत्र नास्ति तो तत्र निषेधः प्रतिषेधः वा कथं स्यात्। जी स्वामी कर्मणि इति शब्दोच्चारणपूर्वकं कर्तरि षष्ठ्याः प्रतिषेधेन या षष्ठी परिशेषिता तस्याः समासनिषेध इति अतएव महाभाष्ये कर्मणि इति शब्दम् उच्चार्य या षष्ठी इति तावद् एव उक्तं न तु विहितम् इति तस्मात् सर्वथापि ब्रह्मदर्शनम् इति समासो युक्तः। युक्तः। एतावत्पर्यन्तं हाँ पञ्चदशस्य व्याख्यानम्। एवं चिकीर्षित प्रतिज्ञायामेव स्वचिकीर्षितस्य भाष्यस्य परभाष्यादिभ्यो अतिशयसूत्रात् सूत्रस्य अनुसारित्वप्रदर्शनेन आविष्कृतः अथ गुणान्तरप्रदर्शनेन अपि आविष्क्रियते श्रीमताम् इति। श्रीमतां व्यास त्रिवेदी ऋचः सामान्य जो मुंसी साहि श्रीरमृता सताम् इति श्रुतेः। जी स्वामी श्रीमतां व्याससूत्राणां श्रीकण्ठी यः प्रकाशते मधुरो भाष्यगन्धर्सन्दर्भो महार्थो नातिविस्तरः पर्वतं निराकृत्य स्वमतं विशिंशितुम् इदानीं षष्ठः श्लोकः प्रवृत्तः। जी ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सततपच्चकृत्य परायणे चिदानंद घन स्वात्म परमार्थावभास नर नर आचार्य चलेगा कम देगा नर